सिद्धम् सिद्धम् अहम् आमोदवर्धन कौण्डिन्यः अस्मि मम अन्यत् नाम आमोदाचार्यः अपि वर्तते अहम् स्वाध्यायशालया सह सम्बद्धः अस्मि वृत्त्यर्थम् अस्मिन् विद्यापीठे वाल्मीकि विद्यापीठे शुक्लयजुर्वेदं पाठयामि कुत्र अस्ति वाल्मीकि विद्यापीठं वाल्मीकि विद्यापीठं काष्ठमण्डप नगरस्य प्रदर्शनी मार्गे वर्तते तत्र बहवः विषयाः पाठ्यन्ते पाठ्यन्ते यथा शुक्लयजुर्वेदः ऋग्वेदः अपि पाठ्यते सामवेदः अपि पाठ्यते अथर्ववेदः अपि पाठ्यते तत्र व्याकरणं पूर्वमीमांसा सांकरवेदान्तः नव्यन्यायः प्राचीनन्यायः धर्मशास्त्रम् इतिहासपुराणं बौद्धदर्शनम् इत्यादयः विषयाः पाठ्यन्ते केचन आधुनिकाः विषयाः अपि पाठ्यन्ते यथा अर्थशास्त्रं राजनीतिशास्त्रं गणितम् आङ्ग्लभाषा नैपालीयभाषा इत्यादयः विषयाः अपि पाठ्यन्ते किन्तु अधुना संस्कृतस्य पठनं पाठनञ्च क्षीणप्रायं दृश्यते किन्तु तस्य संवर्धनार्थम् अस्माभिः प्रयासः क्रियते वयं प्रयासरताः स्मः तत्र भारतवर्षीयजनैः संस्कृतवाङ्मयस्य रक्षायाम् आचारस्य रक्षायाञ्च विशेषेण प्रयत्नः कर्तव्यः विशेषतः ब्राह्मणैस्तु तत्र विशेषः प्रयासः कर्तव्यः वेदाध्ययनार्थमपि तैरेव सम्यक् प्रयासः कर्तव्यः तत्र परम्परागतरूपेण शास्त्रीयपद्धतिः वर्तते ततः एव तत्र शास्त्रीयपद्धतिः पृथक् वर्तते वेदाध्ययनस्य तदर्थम् अस्माभिः गृहे एव प्रयासः कार्यः विद्यापीठे आधुनिकदृष्ट्या पठनं पाठनं भवति तेन अपि पठनेन पाठनेन सामान्य ज्ञानं भवितुम् अर्हति किन्तु वेदाध्ययनस्य यद् महात्म्यं वर्तते तस्य कृते अस्माभिः गुरुमुखोच्चारणानुच्चारणपूर्वकमेव अध्ययनं कर्तव्यं तदर्थम् अस्माभिः सदाचारस्य पालनं कर्तव्यं तत्र नियमः पालनीयः ततः गुरुसकाशात् वेदाध्ययनं कर्तव्यम् इति नियमः वर्तते स्वाध्यायोध्येतव्यः इति अस्माकं श्रुतिः अपि कथयति तदर्थम् अस्माभिः ब्राह्मणे विशेषतः कार्यं कर्तव्यं पतञ्जलिमुनिना अपि ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदोध्येयो ज्ञः इति इत्युक्तं वर्तते अतः अस्माभिः तस्य अनुसरणं कार्यं संस्कृतभाषायाः प्रचारार्थमपि अस्माभिः विशेषः रूपेण प्रयासः कार्यः अस्माभिः स्वकीयेभ्यः पुत्रेभ्यः अपि संस्कृतभाषायाः ज्ञानं देयं यद्यपि ते आधुनिकीं शिक्षां गृह्णन्ति तर्ह्यपि अस्माभिः स्वसदाचारस्य संस्कृतेः ज्ञानार्थं तेभ्यः संस्कृतभाषा शिक्षणीया इति अस्माकं मतं वर्तते शोभनम् भवतः बाल्ये अपि गृहे संस्कृतवातावरणम् आसीत् इति श्रुतं भवतः पितृचरणैः अस्ति तत्र अस्माकं पितरः तत्र कौण्डिन्यायनमाघाः आसन् तर्हि तु अस्माभिः एव सः संस्कृते एव वार्तालापः कृतः आसीत् मम चतुर्थः भ्राता अधुना आधुनिकः चिकित्सकः वर्तते सम्मोदाचार्यः सः तु सर्वप्रथमं संस्कृते एव उक्तवान् तस्य वाणी प्रस्फुटिता अभूत् संस्कृतभाषायामेव अधुनापि वयं समये समये संस्कृतभाषायामेव गृहे वार्तालापं कुर्मः अन्यैस्सह अपि यदा संस्कृतज्ञास्सन्ति तदा तैस्सह संस्कृते एव वक्तुम् इच्छामः भवता किं पाठ्यते अत्र अत्र मया शुक्लयजुर्वेदः पाठ्यते मया अस्मिन्नेव विद्यापीठे अधीतम् औपचारिकरूपेण तत्र वाराण्यस्यामपि गत्वा तत्र पूर्वमध्यमपरीक्षा वाराणसीतः उत्तीर्णा ततः आचार्यपर्यन्तम् अत्रैव अस्मिन्नेव विद्यापीठे अहम् अधीतवान् ततः पुनः विद्यावारिध्यर्थं वाराणसीं गतवान् ततः विद्यावारिधि उपाधि
गृहीतः मया अधुना अत्रैव तत्र संस्कृतभाषायाम् अत्र सहप्राध्यापकः इति कथयन्ति, आङ्ग्लभाषायाम् असोसियेट् प्रोफेसर् इति पदे अहम् अस्मि. उत्तमं महोदय, धन्यवादाः. विद्यावारिधेः विषयः कः आसीत्? विषयः वर्तते मध्यन्दिनीयवासने शुक्लयजुर्वेदमन्त्रसंहितायाः मुद्रितरूपाणां शुक्लयजुर्वेदप्रातिशाख्यदृष्ट्या समीक्षात्मकम् अध्ययनम्. अस्मिन् विषये अहं किञ्चित् कथयामि. अधुना मुद्रिताः सन्ति वेदस्य पुस्तकानि, मुद्रितानि सन्ति, बहूनि सन्ति. तत्र शरमण्यदेशादपि सर्वप्रथमं शुक्लयजुर्वेदस्य पुस्तकं मुद्रितं. भारतवर्षे अपि बहूनि संस्करणानि मुद्रितानि सन्ति. तथापि तेषु मध्ये भगवान् वेदः इत्याख्यः ग्रन्थः शुद्धतमः दृश्यते. तत्र ऋग्वेदसंहिता मुद्रिता वर्तते, यजुर्वेदस्य स्थाने शुक्लयजुर्वेदस्य माध्यन्दिनीयसंहिता मुद्रिता वर्तते. तत्र सामवेदः अपि मुद्रितः वर्तते, अथर्ववेदः अपि मुद्रितः वर्तते. चतुर्वेदः एव तत्र मुद्रिताः सन्ति. सपरिशुद्धतमः तत्संस्करणं परिशुद्धतमं वर्तते. किन्तु तत्रापि शुक्लयजुर्वेदे या अशुद्धयः मया दृष्टाः तेषां संशोधनं मया मम शोधग्रन्थे कृतं वर्तते. तत्र शुक्लयजुर्वेदप्रातिशाख्यस्य आधारे, याज्ञवल्क्यशिक्षायाः आधारे, काकीयप्रतिज्ञासूत्रस्य आधारे, अन्यैः अपि अन्येषामपि शिक्षाग्रन्थानाम् आधारे तत्र याः त्रुटयः दृष्टाः तेषां संशोधनं मया कृतं वर्तते. महत्त्वपूर्णविषयः वर्तते. अथ वयं चिन्तयामः नेपालदेशतः परिशुद्धतमं संस्करणं शुक्लयजुर्वेदस्य मुद्रितं भवतु इति परिचिन्तयामः. किन्तु तदर्थं साहाय्यम् अपि आवश्यकं भवति. सर्वकारस्तु साहाय्यं नैव करोति. अन्ये धनिकाः अपि मन्दिरनिर्माणे अन्येषु कार्येषु व्यापिताः सन्ति, वेदस्य महत्त्वं नैव जानन्ति. अतः तत् कार्यं शीघ्रं नैव जातं. किन्तु वयं विचारयामः भगवान् वेदः इत्याख्यं यत् संस्करणं वर्तते वेदस्य, तत्र शुक्लयजुर्वेदस्य मुद्रणम् अस्ति, तत् शुद्धतमं वर्तते. अधुना उपलब्धेषु संस्करणेषु शुद्धतमं वर्तते. तथापि तत्रापि सन्ति काश्चन स्त्रुटयः. तासामपि संशोधनं कृत्वा स्वाध्यायशालातः एव एकं परिशुद्धं संस्करणं मुद्रितं भवतु इति अस्माकं विचारः वर्तते. तदर्थं वयं प्रयासरताः अपि स्मः. वेदोच्चारणस्यापि पठनस्यापि अत्र परम्परा अस्ति वा? तथा सुदीर्घा परम्परा तु नास्ति. सा परम्परा भारतवर्षीया एव, पृथक् परम्परा नेपालदेशे नास्ति. यतः नेपालदेशस्य प्राचीनः वैदिकः अपि ततः एव अध्ययनं कृत्वा अत्र अध्यापितवन्तः. अतः पृथक् परम्परा तु नास्ति, प्रथम परम्परा नास्ति. तथापि अत्र शुक्लयजुर्वेदस्य माध्यन्दिनीयशाखा परम्परागतरूपेण पाठ्यते. तस्य गृह्यसूत्रं वर्तते पारस्करिकगृह्यसूत्रं. तस्य एव आधारे अस्माकं संस्कारकर्माणि भवन्ति. अन्ते अतः माध्यन्दिनीयशाखायाः प्रचलनं वर्तते शुक्लयजुर्वेदस्य अत्र. तत्र अन्यापि मम बालिशप्रश्नः, यतोहि बहु न्यूनमेव जानामि, अल्पं जानामि. अत्र कीदृशाः ब्राह्मणाः वर्तन्ते अत्र इति जिज्ञासा. विविधाः ब्राह्मणस्य वर्गाः तत्र मुख्यतः द्वौ वर्गौ अत्र नेपालीयभाषा तत्र द्वौ मुख्यतः प्रथमं द्वौ वर्गौ तत्र नैपालीयभाषायां कथयन्ति. कुर्विया ब्राह्मणः एके, अन्ये सन्ति कुमायी ब्राह्मणः
इति तत्र पुरिया ब्राह्मण समुदाये अपि उपाध्याय ब्राह्मणः उच्चकुलीनः तत्र अन्य जैसी ब्राह्मणः इति सन्ति द्वितीय वर्गस्थ सन्ति तत्र कुमाई ब्राह्मणे तादृशः भेदः सम्यक् नानुभूयते किन्तु तत्रापि वर्तते इति कथयन्ति किन्तु अत्र पूर्वीया ब्राह्मणेषु उपाध्याय ब्राह्मणः सर्वोच्च तत्र आचार सदाचारणे तत्र विवाह सम्बन्धे अपि तेषां वैशिष्ट्यं वर्तते एकदा विवाह भवति तर्हि विवाह विच्छेदः अपि नैव भवितुम् अर्हति तत्र विधवा विवाह अपि नैव भवति ते शुद्धकुलीनः उच्चवर्गीयः ब्राह्मणः सन्ति ते पूर्वीय उपाध्याय ब्राह्मणः कथ्यन्ते तेषां मुख्यतः वेदाध्ययनस्य अधिकारः तेषां वर्तते शास्त्रीयरूपेण ते स्मार्ता वा नो चेत् श्रोत्रिया वा तत्र श्रोत्रिया इति कथनीयः किन्तु वेदाध्ययनस्य परम्परा विच्छि